नमस्कारः। इदानीं कथा ददातु गृह्णातु, हास्यकथा अस्ति। कश्चन ग्रामः ग्रामे एकः कृपणः वसति। सः कस्मै अपि कदापि किमपि न ददाति। एकदा सः कृपणः अन्यं ग्रामं गच्छति। मार्गे नदी अस्ति, तत्र नौका अस्ति, नाविकः अपि अस्ति। कृपणः नौकायाम् उपविशति। नौकया नाविकेन सह कृपणः गच्छति। यदा नौका किञ्चित् दूरं गच्छति तदा वृष्टिः भवति, वायुः वेगेन वहति, नौका आन्दोलयति। कृपणः भीतः भवति, सः जले पतति। किन्तु सः तरणं न जानाति। सः उच्चैः वदति, रक्षतु रक्षतु। नाविकः वदति, भोः हस्तं शीघ्रं ददातु। परन्तु एषः महाकृपणः, कदापि किमपि न ददाति, स्वस्य हस्तमपि न ददाति। नाविकः चिन्तयति, एषः मूर्खः। सः एकम् उपायं करोति। सः वदति, भोः मम हस्तं स्वीकरोतु इति। कृपणः झटिति हस्तद्वयेन नाविकस्य हस्तं गृह्णाति। नौकायाः तटे आगच्छति च। धन्यवादः।